नत्वा साम्बं शिवं ब्रह्म नागेशः कुरुते सुधीः बालानां सुखबोधाय परिभाषेन्दुशेखरम्। इदानीं परिभाषेन्दुशेखरग्रन्थं वयं पठामः। तत्र अस्मिन् पर्वणि अस्मिन् सेमेस्टर् मध्ये तावत् 11 परिभाषायाः आरभ्य 25 परिभाषापर्यन्तं परिभाषायाः समाप्तिं यावत् पाठ्यविषयः अस्ति। इदानीम् अत्र ननु अस्मिन् ग्रन्थे 11 परिभाषा अस्ति। यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति। आरम्भकाले एव अहम् उक्तवान् सर्वस्याः अपि परिभाषायाः आरम्भकाले अवतारिका इति अवतारिकावाक्यम् इति किञ्चित् विद्यते, अवतारिका इति काचन विद्यते। अवतारिका नाम वयं तावत् इंट्रोडक्शन् इति वदामः। इंट्रोडक्शन् इति कस्यचित् विषयस्य प्रस्तुतेः प्राक् सामान्यतया तं विषयम् अधिकृत्य किञ्चित् वक्तव्यं, तदेव प्रस्तावः प्रस्तावना इति उच्यते। प्रस्तावनार्थं तदेव अवतारिका इत्यपि उच्यते। अवतारिका अवतारिका नाम कस्याश्चन परिभाषायाः अवतरणम्। अवतरणं नाम वयं तावत् डौन्लोड् इति वदामः किल, डौन्लोड् एव अवतरणम्। अवतारिका इत्युक्ते डौन्लोड् करणार्थं यत् करणं विद्यते तत् अवतारिका। उदाहरणार्थं यूट्यूब् मध्ये तावत् किञ्चित् विद्यते, यूट्यूब् मध्ये किञ्चित् वीडियो अस्ति, तत् डौन्लोड् यदि कर्तव्यम् अस्माकं डिवैस् मध्ये अस्माकं यन्त्रमध्ये यदि डौन्लोड् कर्तव्यं तर्हि तदर्थम् उपायः नैव विद्यते। वयं किं कुर्मः, तदर्थम् अन्यत् एकम् आप् विद्यते, अप्लिकेशन् विद्यते, तत् प्रथमं डौन्लोड् कृत्वा तद्वारा यूट्यूब् मध्ये यत् अस्ति तस्य डौन्लोड् कुर्मः। एवञ्च तस्याः एव अवतारिका इति नाम। इत्युक्ते अवतरणं नाम डौन्लोड्। डौन्लोड् करणार्थं यत् कारणं विद्यते तदेव अवतारकम् इति विद्यते। तदर्थम् एकम् आप् विद्यते किल, यूट्यूब् वीडियो डौन्लोड् करणार्थं यत् उपयोगी विद्यते तत् अवतारिका, अवतारकम् इति वद्। तद्वद् अत्रापि अवतारिका इति विद्यते। सर्वस्याः अपि परिभाषायाः आरम्भकाले एवं भवेत्। ननु प्रणिदापयति इत्यादौ दारूपस्य विधीयमाना घुसंज्ञा दापेः न स्यात् अत आह। तत्र प्रणिदापयति इति एकं रूपं, प्र इति एकः उपसर्गः, नि इति एकः उपसर्गः, तदनन्तरं दापयति इति एकं तिङन्तं पदं। दापयति नाम एतत् किम् इत्युक्ते ददाति इति एकं तिङन्तं पदं, तद्वत् दापयति इत्यपि तिङन्तं पदं। ददाति इत्युक्ते तत्र शुद्धः दा धातुः, दापयति इति निजन्तः धातुः। इत्युक्ते देवदत्तः किञ्चित् ददाति, यज्ञदत्तः देवदत्तं प्रेरयति, दानार्थं प्रेरयति। एवञ्च अस्माभिः एवं वक्तव्यं, देवदत्तः ददाति, यज्ञदत्तः दापयति इति वक्तव्यम्। इत्युक्ते कार्यम् अन्यः कश्चन करोति, यः कार्यं करोति तं यस्तावत् अन्यः प्रेरयति सः प्रेरकः इत्युच्यते। एवञ्च देवदत्तः ददाति, यज्ञदत्तः दापयति। दापयति इति सः प्रयोगः निजन्तप्रयोगः इति उच्यते। निजन्त, निच् इति एकः प्रत्ययः, एवञ्च निजन्तः प्रयोगः। ददाति इति शुद्धः धातुः, दापयति इति निजन्तः धातुः। अवगतं वा? इदानीं पश्यतु, तत्र प्रणिददाति इति एकः प्रयोगः, प्रणिदापयति इति अन्यः प्रयोगः। एतद् उभयमपि साधु एव। अस्माकं संशयः, प्रणिदापयति इत्यत्र नी इति मूर्धन्यः नकारः श्रूयते, परन्तु दन्त्यः एव किल नकारः तत्र स्यात्। नी इति दन्त्यनकारः, प्र परा अप सम अनु अव निस् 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 निर् दुस् दुर् वि आङ् नि अधि अपि इति तावत् नी इति दन्त्यः नकारः।
परन्तु प्रयोगे प्रणिददाति इति मूर्धन्यः श्रूयते, प्रणिदापयति इत्यपि मूर्धन्यः श्रूयते। कथं वा केन सूत्रेण मूर्धन्यः भवति इति संशयः। तदर्थम् एकं सूत्रं विद्यते, नेर् गादा नादा पादा पत घुमास्यति इति एकं सूत्रं। तस्य सूत्रस्य अयम् अर्थः इत्युक्ते इदानीं पूर्वत्र उपसर्गः स्यात्, उपसर्गे रेफः स्यात्, तादृश उपसर्गात् पूर्वं नि इति अन्यः एकः उपसर्गः स्यात्, परत्र तावत् एते सर्वेपि भवेयुः। एते इत्युक्ते के इत्युक्ते गद नद पद पत घु मास्यति हन्ति याति वाति द्राति साप्ति इति एते सर्वेपि भवेयुः। एते सर्वे धातवः। गद नद पद पत इति एते सर्वेपि धातवः। तर्हि अयम् अर्थः पुनः एकवारं वदामि। लक्ष्ये प्रथमं नि इति उपसर्गः स्यात्, ततः परम् अन्यः कोऽपि उपसर्गः स्यात्, यः कोऽपि भवितुमर्हति, तस्मिन् उपसर्गे रेफः स्यात् द्वितीयः। तृतीयः तावत् केचन धातवः। के धातवः इत्युक्ते अस्मिन् सूत्रे ये धातवः पठिताः, गद नद पत पत इति एते सर्वेपि, एते यदि भवेयुः तर्हि तत्र विद्यमानस्य दन्त्यनकारस्य किं भवति इत्युक्ते किं भवति इत्युक्ते पूर्वत्र विद्यमानस्य, अहं तावत् अन्यथा उक्तवान्, मन्यते किञ्चित् परिवर्तयामि अहं। नेः इति प्रथमं तावत् उपसर्गः स्यात्, तत्र रेफः स्यात्। प्रथमम् उपसर्गः तत्र रेफः स्यात्। द्वितीयः तावत् नि इति प्रापराप सम्मनु अव निस् निर् दुस् दुर् वि आङ् नि इति नि इति विद्यते किल, सः नि स्यात्। तदनन्तरं तावत् एते धातवः स्युः। एतादृशसन्दर्भे मध्ये विद्यमानः नि इति विद्यते किल, तत्र विद्यमानस्य दन्त्यनकारस्य मूर्धन्यः भवति इति सूत्रस्य अर्थः। अवगतं वा? तर्हि एकम् उदाहरणं स्वीकुर्मः। तत्र घु इति निर्दिष्टं, गद नद पद पत घु इति। घु नाम किम् इति प्रश्ने घु इति एका संज्ञा। केषां संज्ञा इति पृष्टे दाधाघु अदाप् इति एकं सूत्रं। तस्य सूत्रस्य कः अर्थः इति पृष्टे, दा इति चत्वारः धातवः, दा इति चत्वारः, दाण् दाने, तदनन्तरं तावत् देङ् प्रणिदाने, तदनन्तरं तावत् दैप् शोधने, तदनन्तरं दाप् लवने दैप् शोधने इति चत्वारः। एते सर्वेपि दा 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 इत्येव भवेयुः। अन्ते किञ्चित् कार्यं कर्तव्यं, तदनन्तरं दा दा इत्येव भवेयुः। दा रूपाः धातवः चत्वारः। तदनन्तरं धा रूपौ द्वौ धातु, धा इति धेट् पाने इति धातवः डुधान्यधारणपोषणयोः। तत्रापि डुधान्यदाने इति एकः धातुः, अत्रापि डुधान्यधारणपोषणयोः इति एकः धातुः। किम् आयातं, दा इति चत्वारः धातवः, धा इति द्वौ धातु मिलित्वा षण्णां घु इति संज्ञा। दाधा घु अदाप् इति सूत्रस्य अर्थः। अदाप् इति एकः विषयः विद्यते, तं विषयम् अनन्तरं वदामि, इदानीं त्यजामि। एवञ्च अस्माभिः किं ज्ञेयं, व्याकरणशास्त्रे दादा दादा इति, दा इति वस्तुतः न तत्र डुदान्यदाने इति भवति, देङ् प्रणिदाने इति भवति, दैप् शोधने इति भवति, लवणे इति लवनार्थकः। चतुर्णामपि धातूनां दा इत्येव रूपं भवति अन्ते। अन्ते इत्युक्ते किञ्चित् कार्यं कृत्वा अन्ते दा इत्येव भवति। एतेषां चतुर्णां तत्र अन्ययोः द्वयोः धात्वोः मिलित्वा षण्णां घु इति संज्ञा। अवगतं वा? घु इति संज्ञा। तर्हि व्याकरणे यदि पाणिनिः कदाचित् घु इति वदति तर्हि एतेषां षण्णामपि ज्ञानम् अस्माभिः स्यात्। एवमस्ति। पुनः अत्र आगच्छतु। किम् उक्तम् इत्युक्ते, लक्ष्ये प्रथमम् एकः उपसर्गः, उपसर्गे रेफः स्यात् एकः। तदनन्तरं द्वितीयः अन्यः कः इत्युक्ते, अन्यः तावत् नि इति एकः उपसर्गः। ततः परं तावत्
एते सर्वेपि भवेयुः। उदाहरणार्थं घु इति स्यात्। घु नाम दा धातुः। घु इति गुसंज्ञकेषु धातुषु येषां धातूनां घु इति संज्ञा अस्ति तेषां धातूनां मध्ये तत्र दा धातुः अपि अन्यतमः। एवञ्च दा धातुः स्यात् तदानीं किं भवति नि इत्यस्य नि इति भवति। पश्यतु प्रानि ददाति इति विद्यते किल तत्र दा इति घुसंज्ञकः धातुः विद्यते प्र इति उपसर्गः तत्र रेफः विद्यते नि इति अयम् उपसर्गः विद्यते। एवञ्च तत्र विद्यमानस्य दन्त्यनकारस्य मूर्धन्ये कृते प्रणिदापयति इत्येतत् प्रणिदापयति इति मूर्धन्यः प्रणिददाति इति मूर्धन्यः भवति। किं भवति प्रणिददाति इति मूर्धन्यः भवति। इष्टं रूपं सिद्ध्यति भवतु तद्गतम् इदं समाप्तम्। इदानीं पश्यतु मया किम् उक्तं देवदत्तः ददाति यज्ञदत्तः दापयति इति उक्तं किल सः निजन्तः प्रयोगः। कः निजन्तः प्रयोगः तत् एकं स्वीकरोतु। तत्रापि प्र इति उपसर्गः नि इति धातुः दापयति इति प्रयोगः। तर्हि प्र नि दापयति। इदानीं पश्यतु प्र इति स एव उपसर्गः विद्यते रेफः निमित्तं विद्यते पूर्वनिमित्तं विद्यते नि इति मध्ये सः उपसर्गः विद्यते। तदनन्तरं तावत् दापि इति विद्यते। दापयति इत्यत्र दापि इति एतत् किम् इति प्रश्नः। किमित्युक्ते दा इति शुद्धः धातुः ततः परं तावत् निच् प्रत्ययः तत्र हेतुमण्निच् इति तस्य नाम। इत्युक्ते प्रेरणा यः प्रेरणां करोति तादृश प्रेरणां बोधयितुं निच् प्रत्ययः भवति। तर्हि दा निच् निच् इति प्रत्यये नकारस्य चुटु इति संज्ञालोपः चकारस्यापि लोपः इ इति अवशिष्यते। दा इ तस्य तावत् पुक् इति एकः आगमः भवति। पुक् आगमः अर्ति ह्रीब्लीरीक्नु ईक्ष्मायि यातां पुग्नौ इति। तर्हि पुक् तत्र प केवलं पकारः अवशिष्यते। तर्हि पश्यतु दा प इ दापि भवति। देवदत्तः ददाति इत्यत्र शुद्धः दा धातुः। यज्ञदत्तः दापयति इत्यत्र निच् प्रत्ययः पूर्वं तावत् पुक् आगमः। पूर्वं तावत् पुक् कस्य आगमः इत्युक्ते दा इत्यस्य आगमः। आगमः नाम एकस्य वर्णस्य अथवा पदस्य समीपे अन्यः नूतनः यदि समीपे आगच्छेत् तर्हि समीपे आगतस्य आगमः इति नाम। आगमः नाम आगमनमेव किल। एवञ्च समीपे यः आगतः सः आगमः इति उच्यते। इदानीं पश्यतु देवदत्तः ददाति इत्यत्र केवलं दा धातुः। यज्ञदत्तः दापयति इत्यत्र तस्य एव धा धातोः परत्र प इति पुक् आगमः अस्ति। एवमेव भेदः। ददाति इत्यत्र आगमः नास्ति। दापयति इत्यत्र दाप् इ इति पुक् आगमः अस्ति इति उभयोः भेदः। इदानीं प्रणिददाति इत्यत्र मूर्धन्यः नकारः अस्माभिः कृतः। प्रणिदापयति इत्यत्र मूर्धन्यः भवति वा न वा इति संशयः। किं कारणम् इत्युक्ते पाणिनिः किम् उक्तवान् दादाघु अदापि इत्यत्र शुद्धस्य दा धातोः एव घु इति संज्ञां कृतवान्। तर्हि घु इति यदा पाणिनिः वदति तदानीं शुद्धः एव दा धातुः अस्माकं स्मृतिपथम् आगच्छेत्। एवञ्च शुद्ध दा धातुः यदा परत्र विद्यते तदानीमेव णत्वं भवति। प्रणिददाति इत्यत्र प्रणिदापयति इत्यत्र दाप् इति अस्ति। शुद्धः नास्ति। पकारः समीपे अस्ति। एवञ्च दापि परे इत्युक्ते तत्र दाप् इत्यत्र दा इत्यस्य गुसंज्ञा अस्ति परन्तु पकार विशिष्टः दा अस्ति इति कारणात् तस्मिन् परे नत्वं न भवति किल इति अस्माकं संशयः। तर्हि प्रणिददाति इत्यत्र नत्वं भवेत् प्रणिदापयति इत्यत्र नत्वं न भवेत्। यतः प्रणिददाति इत्यत्र शुद्धः दा इति घुसंज्ञकः धातुः। प्रणिदापयति इत्यत्र तावत् पुगागम विशिष्टः एव तस्य घुसंज्ञा न भवति इति कारणात् प्रणिदापयति इत्यत्र नत्वं न भवति इति अस्माकं संशयः। परन्तु लोकप्रयोगः इष्टप्रयोगः कथमस्ति इत्युक्ते
प्रणिदापयति इति तत्रापि मूर्धन्यः श्रूयते लोके। तत् कथं तदर्थम् एकः उपायः अस्माभिः कर्तव्यः व्याकरणशास्त्रे। अतः इयं परिभाषा प्राचीनव्याकरणशास्त्रे अस्ति। इयं परिभाषा, सा परिभाषा अस्माकं व्याकरणशास्त्रे अपि स्वीक्रियते। तस्याः अवतारिका ननु प्रणिदापयति इत्यादौ दारूपस्य विधीयमाना घुसंज्ञा। घुसंज्ञा कस्य विधीयते? दाधाघु अदापिति केवलं दाधातोः एव घुसंज्ञा विहिता। सा घुसंज्ञा दाप् इत्युक्ते पुगागम विशिष्टस्य घुसंज्ञा न भवति। यदि न भवति तर्हि दाप् इत्येतस्मिन् परे नत्वं न भवति किल, परन्तु अस्माकं स्यात् किल, किं कर्तव्यम् इति प्रश्नः। घुसंज्ञा दापेः न स्यात्। दापिः इत्युक्ते दा पुगागमः तादृशः निर्दिश्यते दापी इति। दापेः न स्यात्। अतः आह यदागमाः तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति। एवञ्च एकः आगमः यस्य आगमः आगच्छति तस्य अवयवः भवति अयं। तस्य अवयवः भवति अयम्। एवञ्च यदा सः प्रधानः निर्दिश्यते तदानीम् अयम् अवयवः अपि स्वीकर्तव्यः इति वदति। उदाहरणम्, एकः शिशुः अस्ति, जन्मकाले तस्य तावत् केशाः न भवन्ति, परन्तु किञ्चित् कालानन्तरं क्रमेण केशाः भवन्ति। सः बालः यत्र यत्र गच्छति तत्र केशाः अपि गच्छन्ति। एवञ्च केशाः उत्पत्तिकाले जननकाले तस्य शरीरे न सन्ति, तथापि उत्पत्त्यनन्तरं तस्य बालकस्य ते केशाः अवयवाः भूत्वा सः बालः यत्र यत्र गच्छति तत्र सर्वत्र एते केशाः अपि तेन सहैव गच्छन्ति। तद्वत् दा इति शुद्धः धातुः, पुक् तावत् आगमः, पुगागमः तावत् दा इत्यस्य अवयवः भवति। एवञ्च तद्ग्रहणेन यदा यदा दा इति धातुः गृह्यते तत्र सर्वत्र पुगागम विशिष्टः दाप् धातुः अपि ग्राह्यः। एवञ्च पुगागम विशिष्टस्य दा इत्यस्य गुसंज्ञा भवति, कार्यमपि भवति इति सूत्रस्य अर्थः। एवञ्च किं भवति इत्युक्ते प्राणी दापयति इत्यत्रापि नत्वं भवति, रूपं सिद्ध्यति। अतः इयं परिभाषा अस्माकम् आवश्यकी इति ज्ञेयम्। एतावता परिसमापयामि। श्री गुरुभ्यो नमः।